श्रान्तम् समरे चिन्तया स्थिताम् रावणम् जाग्रतो दृष्ट्वा युद्धाय समुपस्थिताम् स्वाहा देवतेष्टसमागम्य द्रष्टुमभ्यागतो ऋणाम् उपगम्य ब्रवीद्रामभगस्तो भगवस्तदा स्वाहा राम राम महाबाहो शृणुवेयम् सनातनम् येन सर्वानरिर्वस्ता समरे विजयिष्यते स्वाहा आदित्यहृदयम् पुण्यम् सर्वशत्रुविनाशनम् जयावहम् जपम् नित्यम् अक्षयम् परमम् शिवम् स्वाहा सर्वमङ्गलमाङ्गल्यम् सर्वपापप्रणाशनम् चिन्ताशोकप्रशमनम् आयुर्वर्धनमुत्तमम् स्वाहा रश्मिवन्तम् समुद्यन्तम् देवासुरनमस्कृतम् पूजयस्वविवस्वन्तम् भास्करम् भुवनेश्वरम् स्वाहा सर्वदेवात्मको हे स तेजस्वी रश्मिभावना हे स देवासुरगणा लोकर्पादिगमस्तिभिः स्वाहा हे स ब्रह्मा स विष्णु स शिवस्कन्धा प्रजापतिः महेन्द्रो धनदाकालो यमसोमो यमाम्पतिः स्वाहा पितरो वसवासाद्या अस्मिनो मरुतो मनो वायुर्मन्ये प्रजा प्राणा ऋतुकर्ता प्रभाकरः स्वाहा आदित्यो सविता सूर्य खगपोषा गवस्तिमान् सुवर्णा सदृशो वानो हिरण्यरेता दिवाकरः स्वाहा हरिरस्वसहस्रान्ते सप्तसप्ते मरीचिमान् तिमिरो मदनः शम्भो स्पष्टा मार्कण्डको सुमान् स्वाहा हिरण्यगर्भः शिशिरस्तपनो हस्करो रवि अग्निर्वोदिते पुत्रा सङ्घाशिशिरनाशनः स्वाहा व्योमनाथस्तमो वेदे ऋग्गजो सामपारगः रणविष्टिरमामित्रो विन्द्रवेदे भवङ्गमः स्वाहा आतपे मण्डले मृत्यो पिङ्गलः सर्वतापनः प्रविर्विश्वो महातेज रक्तसर्वो भवद्भवः स्वाहा नक्षत्राग्रहताराणामदीपो विश्वभावनः तेजसामपि तेजस्वी द्वादशात्मन्नमोऽस्तुते स्वाहा नमः पूर्वाय गिरये पश्चिमाय द्वये नमः ज्योतिर्गणानाम् पतये दिनाधिपतये नमः स्वाहा जयाय जयभद्राय हर्यस्वाय नमो नमः नमो नमः सहस्रांशो आदित्याय नमो नमः स्वाहा नमो उग्राय वीराय सारंगाय नमो नमः नमः पद्मप्रबोधाय प्रचण्डाय नमोऽस्तुते स्वाहा ब्रह्मेशानासुतेशाय सूरायादित्यवर्चसे भास्वते सर्वभक्षाय रुद्राय वपुषे नमः स्वाहा तमोघ्नाय हिमग्नाय शत्रुघ्नाय विरात्मने कृतघ्नाय देवाय ज्योतिषाम्पतये नमः स्वाहा रक्तचामीकराभाय हरये विश्वकर्मणे नमस्तमो विनिघ्नाय रोचये लोकसाक्षिणे स्वाहा नाशयत्ते सभे भूतम् तमेव सृजते प्रभो आयत्ते सतभक्ते स वर्षस्ते स गवस्तिभिः स्वाहा एष दुःखेषु जागर्ते भूतेषु परिनिष्ठिता एष देवाग्निहोत्रम् च फलम् चैवाग्निहोत्रिणाम् स्वाहा देवाः स कृतवश्चैव कृतोनाम् फलमेव च यानि नित्यानि लोकेषु सर्वेषु परमप्रभो स्वाहा येन मापत्सु वृत्तेषु कान्तारेषु भयेषु च कीर्तयन् पुरुषः कश्चिन्नावसीनति राघवः स्वाहा भोजयस्वेनमेकाग्रो देवदेवम् जगत्पतिम् एतत्रैवैतम् जप्त्वा युद्धेषु विजयस्यते स्वाहा अस्मिन् क्षणे महाबाहो रावणम् तम् जयिष्यते एवमुक्ता ततो गस्तो जगामास यथागताम् स्वाहा एतच्छ्रुत्वा महातेजा नष्टशोको भवत्तदा धारयामास सुप्रीतो राघवः प्रयतात्मवान् स्वाहा आदित्यम् प्रेक्ष्य भक्तेदम् परम् हर्षमवाप्तवान् तिराचम्य सुते भूत्वा धनुराधाय वीर्यवान् स्वाहा रावणम् प्रेक्ष्य
महात्मा जयार्थं समुपागमात् सर्वयत्नेन महता वृतस्तस्य वदे भवात् स्वाहा अतरविलवनं निरीक्ष रामं मुनितमना परमं प्रहिष्यमाणः निजप्रतिसंशयं विदित्वा